శ్రీ గురుభ్యో నమః. అందరికీ గురు పౌర్ణమి శుభాకాంక్షలు. గురు పౌర్ణమి సందర్భంగా శ్రీ సాయీశ షట్కం దీన్ని రచించినది జిఆర్ ప్రవీణ ఫ్రమ్ పుట్టపర్తి. प्रदोषकालदर्शनं विशालकेशभूषणं सुशान्तकान्तपालकं नमामि साई शङ्करम्. अनेकनामधारिणं सनातनात्मदर्शकं विनोदविश्वपोषकं मनोभिलाषपूरकम्. अनन्तप्रेमसागरम् अनन्तशान्तिदायकं निरन्तरं भजाम्यहं कृपाकरं प्रभाकरम्. अखण्डविश्वनायकं प्रचण्डकार्यसाधकम् अचिन्त्यज्योतिरूपिणं दयादिभावप्रेरकम्. सुधैर्यहस्तसूचकं प्रभावभावस्थावरं त्वमेव सर्वपावनं ममात्मशक्तिकारकम्. सुकालभक्तपालकं सदानुकूलकारकं विशालभावमूर्तितं सुशीलसायि चिन्मयम्. प्रवीणवीणवैणिकं प्रसादसर्वरक्षकं सुधर्ममूर्तिराघवं सुपावनात्ममानुषम्. सुरेश्वरं मुनीश्वरं महेश्वरं साईश्वरं विभूतिधारिसुन्दरं यजामि तं परात्परम्. त्रिलोकपूज्यनायकं विनीतभक्तपालकं सुनीतिप्रीतिदायकं विभूतिदानशङ्करम्. प्रशान्तिवासिमोहकं सुशान्तिमार्गदर्शकं प्रकान्तिशोभितं मुखं सदा करोमि चिन्तनम्. महागुणज्ञराघवं प्रसन्नरूपिमाधवं परन्तु वद्य साई नाम एकदेवरूपिणम्. नमामि पर्तिनायकं स्मरामि शिर्डिपालकं सदा विधातभाग्यतां त्वमेव साई सुन्दरम्. सदा विधातभाग्यतां त्वमेव साई सुन्दरम्. त्वमेव साई सुन्दरम्. त्वमेव साई सुन्दरम्. ఓం శ్రీ సాయిరామ్. అందరూ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరెన్నో వీడియోల కోసం సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి.